संसारे यावन्तो धार्मिकमतमतान्तराणि सन्ति सर्वाणि तानि कस्यचित् महापुरुषस्य पृष्ठानुगामिनां श्रद्धालूनां संघटितः समाजः बोद्धव्यः। महापुरुषाणाम् एकान्तभजनस्थली एव कालान्तरे तीर्थस्य, आश्रमस्य, मठस्य, मन्दिरस्य च रूपमादधाति। यत्र महापुरुषाणां प्रस्थानानन्तरं तेषां स्मृतौ सिद्धपीठस्य स्थापनं भवति। एवम् उक्तसिद्धपीठाश्रमेण न भवति कोऽपि महापुरुषः। एतस्मात् धर्मः चिरतः एव प्रत्यक्षदर्शि महापुरुषस्य क्षेत्रगत वस्तु आसीत्। गीता एतादृशस्यैव निर्विवाद महापुरुषयोगेश्वरस्य भगवतः श्रीकृष्णस्य अमरवागस्ति, यस्य चिरन्तन सत्यसमूहैः भवतां साक्षात्कारं कारयति। एषा यथार्थगीतायाः सान्द्रमुद्रिका नाम सीडी, तस्याः प्रसारणं च। श्री परमात्मने नमः। यथार्थगीता श्रीमद्भगवद्गीता अथ 11 गताध्याये श्रीकृष्णेन स्वप्रमुखविभूतीनां संक्षिप्तं विवरणं प्रस्तुतम्। किन्तु अर्जुनेन अनुभूतं यन्मया सविस्तरं सामस्त्येन विभूतिज्ञानं हृदयङ्गमायितम्। अर्जुनः कथयति, यत् श्रुत्वा श्रीमद्वचनानि मामकः सकलः मोहः विनष्टः जातः। किन्तु श्रीमतः एतद्वचसा प्रतिपादितं तत्सर्वं प्रत्यक्षं द्रष्टुम् इच्छामि। श्रवणे दर्शने च पूर्वपश्चिमयोः इव महीयान् भेदः अस्ति। कस्यचित् दूरस्थवस्तुनः तत्र गत्वा निरीक्षणेन श्रवणदर्शनयोः भेदः सुतरां सुस्पष्टायते। पश्चात् अर्जुनः विभूतिदर्शनं यदा अकरोत् तदा बहु च कम्पे। क्षमायाचनां कर्तुम् आरेभे। ज्ञानी भयभीतो भवति किम्? अपि तस्य काचित् जिज्ञासा अवशिष्टा भवति? न हि बौद्धिकस्तरीयं ज्ञानं सदा धूम्रायितं भवति। आम्, तज्ज्ञानं यथार्थज्ञानं प्राप्तुं प्रेरणाम् अवश्यं प्रददाति। अतः निवेदयति अर्जुनः। अर्जुन उवाच, मदनुग्रहाय परमं गुह्यमध्यात्मसंगितम् यत्त्वयोक्तं वचस्तेन मोहोऽयं विगतो मम। भगवन् ममोपरि कर्तुमनुग्रहं श्रीमता गोपनीयाध्यात्मप्रवेशाय यदुपदेशो मह्यं प्रदत्तः तेन मदीयमज्ञानं प्रनष्टम्। अहम् अभवं ज्ञानी। भवाप्ययौ हि भूतानां श्रुतौ विस्तरशो मया त्वत्तः कमलपत्राक्ष माहात्म्यमपि चाव्ययम्।
यतो हि हे कमलनयन भूतानामुत्पत्तिः प्रलयश्चाहं सविस्तरं सम्यक् अशृण्वम् तथा भवतः विनाशरहितः अविनाशी प्रभावः अपि मया श्रुतः। एवमेतद्यथार्थत्वम् आत्मानं परमेश्वर द्रष्टुमिच्छामि ते रूपम् ऐश्वरं पुरुषोत्तम। हे परमेश्वर, भवता स्वसंबंधे विषये वा यथा समुच्यते तत्सर्वं तथैव अस्ति, नात्र कोऽपि सन्देहावसरः, किन्तु मया तत्सर्वं केवलम् आकर्णितम्। अतः हे पुरुषोत्तम, पूर्वोक्तम् ऐश्वर्ययुक्तं स्वरूपं प्रत्यक्षं द्रष्टुं वाञ्छामि। मन्यसे यदि तच्छक्यम् मया द्रष्टुमिति प्रभो योगेश्वर ततो मे त्वं दर्शयात्मानमव्ययम्। हे प्रभो, यदि मम द्वारा भवतः तद्रूपं द्रष्टुमस्ति संभवमिति भवताम् इह सुसम्मतिश्च, तर्हि हे योगेश्वर, भवान् निजाविनाशिनः स्वरूपस्य मां दर्शनं कारयतु। इति निवेदनोपरि योगेश्वरः न किमपि प्रतिवादम् अकरोत्। कुतो हि पूर्वम् अनेकप्रसङ्गे योगेश्वरेण अर्जुनं प्रति भणितं यत् त्वं मम अनन्यभक्तः प्रियसखा च असि। अतः पूर्णप्रसन्नतया स्वरूपम् अदर्शयत्। श्रीभगवानुवाच पश्य मे पार्थरूपाणि शतशोऽथ सहस्रशः नानाविधानि दिव्यानि नानावर्णाकृतीनि च। पार्थ, मम शताधिकानि सहस्राधिकानि च विविधवर्णयुतानि विविधाकृति समन्वितानि दिव्यस्वरूपाणि समवलोकय। पश्यादित्यान् वसून् रुद्रान् अश्विनौ मरुतस्तथा बहून्यदृष्टपूर्वाणि पश्याश्चर्याणि भारत। हे भारत, अदितेर्द्वादश पुत्रान्, अष्टवसून्, 11 रुद्रान्, 2 विश्विनौ कुमारौ, 49 मरुतगणांश्च पश्य। तथा पराणि बहूनि पूर्वं त्वद्द्वारा कदापि अनवलोकितानि आश्चर्यमयानि अनेकरूपाणि पश्य। इहैकस्थं जगत्कृत्स्नं पश्याद्य सचराचरम् मम देहे गुडाकेश यच्चान्यद्द्रष्टुमिच्छसि। अर्जुन, साम्प्रतं ममास्मिन् शरीरे एकस्मिन्नेव स्थाने स्थितं चराचरसहितं सम्पूर्णं जगत् पश्य। तथा अपरमपि यत् किञ्चित् द्रष्टुमिच्छसि तदपि सर्वम् अवलोकय। अनेन प्रकारेण
श्लोकत्रयं यावत् श्री भगवान् रूपाणि अदर्शयत्, किन्तु अर्जुनः न किमपि द्रष्टुम् अपारयत्। सः नेत्रे आमृजन्नेव स्थितः। अत एव इत्थं विभूतिं दर्शयमानः भगवान् सहसा विरमति, कथयति च। न तु मां शक्यसे द्रष्टुम् अनेनैव स्वचक्षुषा, दिव्यं ददामि ते चक्षुः पश्य मे योगमैश्वरम्। अर्जुन, त्वं मां स्वनेत्राभ्याम् अर्थात् बौद्धिकदृष्ट्या च अवलोकयितुं समर्थः न असि। अत एव अहं तुभ्यम् अलौकिकीं दिव्यां दृष्टिं प्रयच्छामि। तया दृष्ट्या त्वं मम प्रभावं योगशक्तिं च निरीक्षस्व। इतस्तु योगेश्वर श्रीकृष्णस्य कृपाप्रसादेन अर्जुनाय सैव दिव्यदृष्टिः सुलभायिता। ददर्श च अर्जुनः योगेश्वर व्यासस्य कृपाप्रसादरूपेण यां दृष्टिं सञ्जयः प्राप्तवान्। तया दिव्यदृष्ट्या यत्किञ्चित् अर्जुनः ददर्श तदेव अक्षरशः सञ्जयः अपि समवलोकयाञ्चकार। तस्य प्रभावेण स्वं कल्याणभाग् अरचयत्। स्पष्टमस्ति, कृष्णः आसीत् एकः योगिनः समकक्षः। सञ्जय उवाच। एवमुक्त्वा ततो राजन् महायोगेश्वरो हरिः दर्शयामास पार्थाय परमं रूपमैश्वरम्। सञ्जयः प्रावोचत्, हे राजन्, महायोगेश्वरः हरिः एवमुपर्युक्तप्रकारेण सम्बोध्य ततः पार्थं स्वकीयं परमैश्वर्यसंवलितं दिव्यं स्वस्वरूपम् अदर्शयत्। यः स्वयमस्ति योगी, अन्यमपि योगप्रशिक्षणस्य यस्मिन् वर्तते क्षमता। यो योगस्य अस्ति स्वामी स योगेश्वरः समुच्यते। अनेन प्रकारेण सर्वस्वापहरणकर्ता हरिः अस्ति। चेत् केवलं दुःखस्य हरणं भवेत्, सुखस्य अपहरणं न भवेत्, तदा दुःखमागमिष्यति एव। अतः समस्तपापानां नाशेन साकं सर्वस्वस्य हरणं कृत्वा आत्मरूपप्रदाने यः सक्षमः भवति स एव हरिः अस्ति। सः योगेश्वरः स्वदिव्यस्वरूपं पार्थं दर्शितवान्। पुरतस्तु स आसीत् उपस्थितः। अनेकवक्त्रनयनम् अनेकाद्भुतदर्शनम् अनेकदिव्याभरणम् दिव्यानेकोद्यतायुधम्। अनेकनेत्रैर्मुखैर्युक्तम् अनेकाद्भुतदर्शनीयैर्युक्तम् अनेकदिव्याभूषणैर्युक्तम् स्वकरधृतानेकदिव्यशस्त्रम् तथा दिव्यमाल्याम्बरधरम् दिव्यगन्धानुलेपनम्
सर्वाश्चर्यमयं देवम् अनन्तं विश्वतोमुखम् सदिव्यमालं परिदधद्दिव्यवाससं विहिद्दिव्यगन्धानुलेपनं सर्वप्रकारेणाश्चर्ययुतम् असीमं विराट् स्वरूपं परमदेवात् प्राप्तदिव्यदृष्ट्या ददर्श अर्जुनः। दिवि सूर्यसहस्रस्य भवेद्युगपदुत्थिता यदि भासदृशी सा स्यात् भासस्तस्य महात्मनः। अज्ञानप्रतीकस्तु धृतराष्ट्रः संयमस्वरूपः सञ्जयः यथा पूर्वं सूचितमस्ति। सञ्जयः समुवाच, हे राजन्, आकाशे युगपत् सहस्राणां सूर्यानाम् उदये यावान् प्रकाशो भवति सोऽपि प्रकाशः विश्वरूपस्य तस्य महात्मनः प्रकाशसदृशः कदाचिदेव स्यात्। अत्र श्रीकृष्णः महात्मा एव अस्ति योगेश्वरः च। तत्रैकस्थं जगत्कृत्स्नं प्रविभक्तमनेकधा अपश्यद्देवदेवस्य शरीरे पाण्डवस्तदा। पाण्डुपुत्रार्जुनः नाम पुण्यमेव पाण्डुः अस्ति, पुण्यमेव अनुरागं जनयति। तर्हि सः तस्मिन् समये विविधप्रकारेण विभक्तं निखिलं जगत् तस्य परमदेवस्य शरीरे समवस्थितमेकत्र दृष्टवान्। ततः स विस्मयाविष्टो हृष्टरोमा धनञ्जयः प्रणम्य शिरसा देवं कृताञ्जलिरभाषत। तदनन्तरम् आश्चर्यचकितः प्रमुदितः रोमराजिः सः अर्जुनः परमात्मदेवं शिरसा प्रणामं कृत्वा पूर्वमपि स प्रणामं करोति स्म, किन्तु दृष्टप्रभावः सादरं प्रणामं कृत्वा सः करबद्धः अवादीत्। अत्र अर्जुनः अन्तःकरणेन नमनं कृतवान्, उक्तवान् च। अर्जुन उवाच, पश्यामि देवांस्तव देवदेहे सर्वांस्तथा भूतविशेषसङ्घान् ब्रह्माणमीशं कमलासनस्थं ऋषींश्च सर्वानुरगांश्च दिव्यान्। हे देव, भवच्छरीरे अहं सम्पूर्ण देवगणान् नानाभूतगणसमूहान् कमलासनम् अलङ्कुर्वन्तं ब्रह्माणं महादेवं सम्पूर्णं ऋषिमण्डलं तथा दिव्यसर्पसमूहान् पश्यामि। इदं प्रत्यक्षं दर्शनमासीत्, निराधारा कल्पना नासीत्। किन्तु एवं तदैव सुसम्भवम् अस्ति यदा योगेश्वरः पूर्णत्वप्राप्तमहापुरुषहृदयेन दृष्टिं प्रयच्छेत्।
इदं साधनगम्यम् अस्ति। अनेकबाहूदरवक्त्रनेत्रम् पश्यामि त्वां सर्वतोऽनन्तरूपम्। नान्तं न मध्यं न पुनस्तवादिम् पश्यामि विश्वेश्वर विश्वरूप। विश्वस्वामिन् अहं त्वाम् अनेककरोदरानननयन संयुक्तं तथा सर्वतः अनन्तरूपपरीतं पश्यामि। हे विश्वरूप, नाहं तव आदिं मध्यम् अन्तश्च अवलोकयामि, अर्थात् तव आदिमध्यमान्तानां निर्णयं कर्तुं न पारयामि। किरीटिनं गदिनं चक्रिणं च तेजोराशिं सर्वतो दीप्तिमन्तम् पश्यामि त्वां दुर्निरीक्षं समन्तात् दीप्तानलार्कद्युतिमप्रमेयम्। अहं भवन्तं समुकुटं सगदं सचक्रं सर्वतः प्रकाशमानं तेजस्वरूपं प्रज्वलिद्वह्नि प्रदीप्तादित्यस्वरूपम् अवलोकने दुष्करम्, अर्थात् काठिन्येन दर्शनीयं सर्वतश्च बुद्ध्यादिभिः अग्रहणीयम् अप्रमेयं परिपश्यामि। अनेन प्रकारेण सम्पूर्णैः इन्द्रियैः पूर्णतया समर्पितः भूत्वा योगेश्वरं श्रीकृष्णम् उपर्युक्तरूपेण दृष्ट्वा अर्जुनः श्रीकृष्णस्य स्तवनं कर्तुम् आरभते। त्वमक्षरं परमं वेदितव्यम् त्वमस्य विश्वस्य परं निधानम् त्वमव्ययः शाश्वतधर्मगोप्ता सनातनस्त्वं पुरुषो मतो मे। भगवन्, भवान् वेत्तुं योग्यं परमक्षरमर्थादक्षयः परमात्मास्ति। भवान् अस्य जगतः परमाश्रयः अस्ति। भवान् शाश्वतधर्मस्य रक्षकः अस्ति, तथा भवान् सनातनः अस्ति। एवमस्ति मे मतम्। आत्मनः स्वरूपं किमस्ति? शाश्वतं सनातनम् अव्यक्तम् अनश्वरम् अस्ति। अत्र श्रीकृष्णस्य किं स्वरूपमस्ति? तदेव शाश्वतं सनातनम् अव्यक्तम् अविनाशी, अर्थात् प्राप्तेः अनन्तरं महापुरुषः अपि तस्मिन् आत्मभावे स्थितः भवति। तस्मादेव भगवान् आत्मा च एकलक्षणवन्तौ स्तः। अनादिमध्यान्तमनन्तवीर्यम् अनन्तबाहुं शशिसूर्यनेत्रम् पश्यामि त्वां दीप्तहुताशवक्त्रम् स्वतेजसा विश्वमिदं तपन्तम्। हे परमात्मन्, अहं भवन्तम् आदिमध्यान्तरहितम् अनन्तसामर्थ्यसहितम् अनन्तकरयुतम् पूर्वन्तु सहस्रकराः दृष्टाः, साम्प्रतम् अनन्तकरः दृष्टः हरिः। तथैव चन्द्रसूर्यनेत्रसंयुतम् नाम तदा तु भगवान् बभूव काणः, एकं नेत्रं चन्द्रवत् क्षीणप्रकाशकारकम् अपरं सूर्यवत् सतेजस्कम् तीक्ष्णप्रकाशप्रदम्। नहि
नैतत् किमपि नहि। सूर्यसदृशप्रकाशस्य कारकः चन्द्रमसः इव शीतलताप्रदो गुणः भगवति अवतिष्ठते। शशिसूर्यौ मात्र प्रतीकौ स्तः, अर्थात् चन्द्रसूर्यदृष्टिवन्तं तथा प्रदहद्वह्निस्वरूपं मुखयुतं तथा स्वतेजसा जगदिदं तापयन्तं पश्यामि। द्यावा पृथिव्योरिदमन्तरं हि व्याप्तं त्वयैकेन दिशश्च सर्वाः। दृष्ट्वाद्भुतं रूपमुग्रं तवेदं लोकत्रयं प्रव्यथितं महात्मन्। हे महात्मन्, आकाशवसुन्धरयोः मध्ये सम्पूर्णं नभः तथा दिग्मण्डलमेकमात्रं भवता परिव्याप्तम् अस्ति। भवतः इदम् अलौकिकं भयङ्करं च रूपम् अवलोक्य लोकत्रयम् अतिविषीदति। अमीहि त्वां सुरसङ्घा विशन्ति केचिद्भीताः प्राञ्जलयो गृह्णन्ति। स्वस्तीत्युक्त्वा महर्षिसिद्धसङ्घाः स्तुवन्ति त्वां स्तुतिभिः पुष्कलाभिः। सर्वेषां देवानां समूहाः भवत्येव प्रविशन्तः परिप्रेक्ष्यन्ते। केचन च भयार्ताः करबद्धाः सन्तः भवद्गुणान् गायन्ति। महर्षीणां सिद्धानां च समुदायाः स्वस्ति वाचनम् अर्थात् कल्याणं भूयात् इति समुदीरयन्तः सम्पूर्णैः स्तोत्रैः भवन्तम् ईडन्ते। रुद्रादित्या वसवो ये च साध्या विश्वेश्विनो मरुतश्चोष्मपाश्च गन्धर्वयक्षासुरसिद्धसङ्घा वीक्षन्ते त्वां विस्मिताश्चैव सर्वे। रुद्राः आदित्याः वसूनि साध्याः विश्वे देवाः अश्विनी कुमारौ वायवः ऊष्मप नाम ईश्वरीय ऊष्मायाः ग्रहणकर्ता गन्धर्वाः यक्षाः राक्षसाः सिद्धाश्च इमे सर्वे समुदायबद्धाः साश्चर्यं भवन्तं पश्यन्ति अर्थात् पश्यन्तोऽपि भवन्तं न बुध्यन्ते यतो हि तेषां पार्श्वे न वर्तते सा दिव्यदृष्टिः। श्रीकृष्णेन पूर्वं कथितं यदासुरी स्वभावयुक्ताः जनाः मां तुच्छं मन्वानाः सम्बोधयन्ति सामान्यमनुष्यवत् मां जानन्ति। यदा तु अहं परमभावपरमेश्वररूपेण स्थितः अस्मि, यद्यपि अस्मि मनुष्यशरीरधाराश्रयी, तस्यैवास्ति विस्तारः यत्ते साश्चर्यं पश्यन्ति यथार्थतः न जानन्ति न पश्यन्ति। रूपं महत्ते बहुवक्त्र नेत्रम् महाबाहो बहुबाहुरुपादम् बहूदरं बहुदंष्ट्राकरालम् दृष्ट्वा लोकाः प्रव्यथितास्तथाहम्। हे महाबाहो नाम अत्र श्रीकृष्णः अस्ति
महाबाहुः अर्जुनश्चापि तथैव प्रकृतेः परतः महत्यां सत्तायां यस्य कार्यक्षेत्रं भवेत् सोऽस्ति महाबाहुः। श्रीकृष्णः महानता क्षेत्रे परिपूर्णो वर्तते, अधिकतमायां सीमापरिधौ राजते। अर्जुनः तस्य प्रवेशिकायामस्ति प्रविष्टः, पथि एवास्ति पार्थः। लक्ष्यं प्रवेशमार्गस्य द्वितीयं तीरम् अस्ति। अतएव महाबाहो योगेश्वर, भवतः परिमितेः अधिकं मुखं, नेत्रं, पाणिं, पादं, जघनम्, उदरं, विकृतहनुयुतं रूपं दृष्ट्वा सर्वे लोकाः व्याकुलायन्ते, तथा अहमपि व्याकुलः भवामि। इदानीम् अर्जुनमानसे अजागरित् भयम् यत् श्रीकृष्णः तु एतावान् महान् अस्ति। नभःस्पृशं दीप्तमनेकवर्णम्, व्यात्ताननं दीप्तविशालनेत्रम्, दृष्ट्वा हि त्वां प्रव्यथितान्तरात्मा, धृतिं न विन्दामि शमं च विष्णो। विश्वस्मिन् सर्वत्राणुरूपेण व्याप्त विष्णो, आकाशं स्पृशद्भिः अनेकैः स्वरूपैः प्रकाशमानम्, अनेकैः रूपैर्युक्तं, व्यात्तमुखं, प्रकाशमानैः विशालैर्नेत्रैः युतं भवन्तं समवलोक्य अहं भयभीतान्तःकरणः धैर्यस्य फलं मनसः समाधानकारिकां शान्तिं न लभमानः अस्मि। दंष्ट्राकरालानि च ते मुखानि, दृष्ट्वैव कालानलसन्निभानि, दिशो न जाने न लभे च शर्म, प्रसीद देवेश जगन्निवास। भवतः विकरालदाढपरीतानि, कालस्य अपि कृते परमात्मा अग्निस्वरूपः, कालाग्निः तत्सदृशानि प्रज्वलितानि मुखानि दृष्ट्वा दिग्ज्ञानं न शक्यते कर्तुम्। चतस्रुषु दिक्षु प्रकाशं पर्यालोच्य जायते दिग्भ्रमः। भवतः इदं रूपं दृष्ट्वा न सुखम् अनुभवामि। हे देवेश, हे जगन्निवास, प्रसीदतु भवान्। अमी च त्वां धृतराष्ट्रस्य पुत्राः, सर्वे सहैवावनिपालसङ्घैः, भीष्मो द्रोणः सूतपुत्रस्तथासौ, सहास्मदीयैरपि योधमुख्यैः। ते सर्वे धृतराष्ट्रपुत्राः भूपतीनां समुदायसहिताः भवत्येव प्रवेशं कुर्वन्तः सन्ति। भीष्मपितामहः, द्रोणाचार्यः तथा च सकर्णः च, येन कर्णेन अर्जुनः बहु भयभीतः सकर्णः तथा मम पक्षीयैः वीरैः सहिताः सर्व एव वक्त्राणि ते त्वरमाणा विशन्ति, दंष्ट्राकरालानि भयानकानि, केचिद्विलग्ना दशनान्तरेषु, सन्दृश्यन्ते चूर्णितैरुत्तमाङ्गैः। महता वेगेन भवतः
विकरालाश्मश्रुदाढयुते भयंकरे मुखे प्रविशन्तः सन्ति। तथा तेभ्यः मुखेभ्यः चूर्णशिरस्काः शिरोसहिताः भवतः दशनान्तराले संश्लिष्टाः दृश्यन्ते। ते केन वेगेन प्रविशन्ति तस्यैव वर्णनं प्रस्तूयते। यथा नदीनां बहवोऽम्बुवेगाः समुद्रमेवाभिमुखा द्रवन्ति, तथा तवामी नरलोकवीरा विशन्ति वक्त्राण्यभिविज्वलन्ति। यथा नदीनाम् अपरिमिताः सलिलप्रवाहाः स्वस्मिन् अतीव विकरालाः सन्तः अपि सागराभिमुखं धावन्ति, समुद्रे च प्रविशन्ति, तथैव ते शूरप्रमुखाः वीरसमुदायाः भवतः प्रज्वलिते मुखे समाविशन्ति। अर्थात् ते यद्यपि सन्ति वीराग्रगण्याः, तथापि समुद्रोपमे भवतस्तुण्डे नदीनामिव विलीयन्ते। भवान् समुद्रसन्निभः अस्ति, भवतः समक्षं तेषां बलम् अत्यल्पमस्ति। ते किमर्थं केन प्रकारेण प्रविशन्ति? एतदर्थम् उदाहरणं द्रष्टव्यम्। यथा प्रदीप्तं ज्वलनं पतंगा विशन्ति नाशाय समृद्धवेगा, तथैव नाशाय विशन्ति लोकाः तवापि वक्त्राणि समृद्धवेगा। यथा पतंगाः स्वं विनाशयितुं प्रज्वालिते पावके वेगेनातिशयेन प्रविशन्ति, तथैव इमे सर्वे प्राणिनः प्रनष्टं कर्तुं भवन्मुखे प्रबलवेगेन प्रवेशं कुर्वन्तः सन्ति। लेलीहसे ग्रसमानः समन्तात् लोकान् समग्रान् वदनैर्ज्वलद्भिः, तेजोभिरापूर्य जगत्समग्रम् भासस्तवोग्राः प्रतपन्ति विष्णो। भवान् तान् समस्तलोकान् प्रज्वलितमुखद्वारेण निगलन् सन् लेढि तेषाम् आस्वादनं कुर्वन् वर्तते। हे व्यापनशील परमात्मन्, भवतः अत्युग्रा प्रभा निखिलं जगत् स्वतेजसा व्याप्तं कृत्वा तापयति। तात्पर्यमिदं यत् प्रथमम् आसुरी सम्पत् परमतत्त्वे विलीयते, तदनन्तरं दैवी सम्पदः कापि आवश्यकता न शिष्यते। अतएव दैवी सम्पदपि तस्मिन्नेव स्वरूपे विलीना भवति। अर्जुनः समवलोकितवान् यत् कौरवपक्षीयाः शूराः स्वपक्षीयाश्चापि योद्धारः श्रीकृष्णस्य मुखे विलीनाः भवन्तः सन्ति। स पप्रच्छ, आख्याहि मे को भवानुग्ररूपो नमोऽस्तु ते देववर प्रसीद। विज्ञातुमिच्छामि भवन्तमाद्यं न हि प्रजानामि तव प्रवृत्तिम्। मां ब्रूहि यत् विकरालाकारकः भवान् कोऽस्ति? हे देवेषु श्रेष्ठ, भवते नमः। प्रसीदतु भवान्। आदिस्वरूप
अहं भवन्तं सम्यक् प्रकारेण ज्ञातुं कामये। यथा कोऽस्ति भवान्, किं चिकीर्षति, कुतो हि भवतां प्रवृत्तिं चेष्टां च नाहं ज्ञातुं प्रभवामि। अत उपरि योगेश्वरः कृष्णः ब्रूते। श्रीभगवानुवाच कालोऽस्मि लोकक्षयकृत् प्रवृद्धो लोकान् समाहर्तुमिह प्रवृत्तः। ऋतेऽपि त्वां न भविष्यन्ति सर्वे येव स्थिताः प्रत्यनीकेषु योधाः। अर्जुन, अहं लोकानां विनाशकर्ता प्रवर्धमानः कालः अस्मि। साम्प्रतम् एतान् सर्वान् लोकान् प्रणाशयितुं प्रवृत्तः अस्मि। प्रतिपक्षसेनायां यावन्तः सन्ति योद्धारः ते तव प्रयासाभावेऽपि न स्थास्यन्ति, न ते जीविताः वर्तिष्यन्ते। एतदर्थं प्रवृत्तः अहम्। तस्मात् त्वमुत्तिष्ठ यशो लभस्व जित्वा शत्रून् भुङ्क्ष्व राज्यं समृद्धम्। मयैवैते निहताः पूर्वमेव निमित्तमात्रं भव सव्यसाचिन्। अतएव अर्जुन, त्वं योद्धुं सन्नद्धः भव। कीर्तिं रक्षय, शत्रून् पराजयस्व, समृद्धि संपन्नं राज्यम् उपभुङ्क्ष्व। इमे सर्वे शूराः वीराश्च मया पूर्वमेव मारिताः सन्ति। सव्यसाचिन्, त्वं केवलं निमित्ततां सम्पादय। प्रायः सर्वत्र श्रीकृष्णेन समुद्घोषितं यत् असौ परमात्मा स्वयं किंचिदपि न करोति, न च कारयति, न संयोगं योजयति। मोहावृत्तबुद्धिकारणात् जनाः कथयन्ति यत् परमात्मैव सर्वं कारयति, किन्तु अत्र स परमात्मा तालं सन्ध्वन्य साटोपं सम्पीड्य वा स्वयं विराजते। कथयति च, अर्जुन, सर्वस्य कर्ता धर्ता च अहमस्मि। मम द्वारा सर्वे कौरवाः सन्ति मारिताः। त्वं केवलं युद्धे प्रस्तुतः भव, यशः प्राप्नुहि। एवम् एतदर्थमस्ति यत् सो केवल भगतन्न हितलागी। अर्जुनः ताम् अवस्थां प्राप्तं कृतवान् अस्ति यद् भगवान् स्वयं सतालध्वनिः सन्नद्धो बभूव। अनुराग एव अर्जुनः अस्ति। अनुरागिणां कृते भगवान् सदोपस्थितोऽस्ति। तेषां कर्ता सारथिः अपि भवति परमात्मा। अत्र गीतायां तृतीयवारं साम्राज्यस्य प्रकरणम् उपस्थितम्। प्रथमं तु पार्थः योद्धुं न अकामयत्। तेन कथितम् आसीत् यत् पृथिव्याः निष्कण्टकसाम्राज्ये धनधान्यबहुले तथा देवानामाधिपत्ये लोकत्रयस्य राज्ये च नाहं तदुपायं समवलोकयामि। यः इन्द्रियाणां शोषकं ममेमं शोकं निवारयेत्। यदि स्वबन्धूनां वधजन्यसन्तापः स्थास्यति तदा न अहं कामये भोगम्। श्रीकृष्णेन अर्जुनः सम्बोधितः। चेत् पराजितो भविष्यसि तदा देवत्वं, जेष्यसि चेत् महामहिमगौरवं प्राप्स्यसि।
अत्र च 11 अध्याये कथयति यत् इमे पुरतः विद्यमानाः शत्रवः मम द्वारा मारिताः सन्ति। त्वं मात्र निमित्तं भूत्वा कीर्तिम् अर्जय। समृद्धं राज्यं च भुङ्क्ष्व। पुनः सैव चर्चा यया चर्चया अर्जुनश्चकितो भवति। यत्र शोकं विगलन् न पश्यति किं कृष्णः पुनस्तदेव राज्यं दास्यति? नहि, वस्तुतः विकाराणाम् अन्तेन सह परमात्मस्वरूपस्य स्थितिरेव वास्तविकसमृद्धिः अस्ति। या स्थिरा सम्पत्तिः अस्ति यस्याः कदापि न भवति नाशः, राजयोगस्य परिणामः अस्ति। द्रोणञ्च भीष्मञ्च जयद्रथञ्च कर्णं तथान्यानपि योधवीरान् मया हतांस्त्वं जहिमा व्यथिष्ठा युध्यस्व जेतासि रणे सपत्नान्। एतान् द्रोण भीष्म जयद्रथ कर्णादीन् तथा अन्यान् बहून् मम द्वारा मारितान् सकलान् वीरान् त्वं जहि मा भैषीः। संग्रामे त्वं शत्रून् अवश्यं जेष्यसि, अतः युद्धं कुरु। अत्रापि योगेश्वरेणोक्तं यत् मम द्वारा सर्वे हताः सन्ति इमे, एतान् मृतान् त्वं मारय। स्पष्टं कृतवान् यदहं कर्तास्मि। यदा पंचमाध्यायस्य 13, 14, 15 श्लोके तेन कथितं यत् भगवान् कर्तास्ति। 18 अध्याये स कथयति शुभाशुभ प्रत्येकं कार्यस्य पूर्तौ 5 माध्यमाः सन्ति। अधिष्ठानं, कर्ता, करणं, चेष्टा, दैवञ्च। ये कथयन्ति यत् कैवल्यस्वरूपं परमात्मा करोति ते सन्ति अविवेकिनः, न यथार्थं जानन्ति। अर्थात् भगवान् न करोति। कथमेतादृशः विरोधाभासः? वस्तुतः प्रकृतेः तथा तस्य परमात्मपुरुषस्य अन्तराले वर्तते सीमारेखैका। यावत् प्रकृतेः परमाणूनां प्रभावः अधिकः भवति तावन् माया प्रेरणां ददाति। यदा साधकः तदुपरि सन्तिष्ठते ईश्वरेष्टस्य अथवा सद्गुरोश्च कार्यक्षेत्रे प्रवेशं प्राप्तं करोति, ततः सद्गुरुः अर्थात् स्मरणीयं प्रेरकस्य स्थाने सद्गुरुः, आत्मा, परमात्मा, इष्टः, भगवान् सर्वे पर्यायाः सन्ति। किमपि वदानि भगवानेव कथयति। अतः हृदयेन रथी भवति, आत्मना जागृतो भूत्वा तस्यानुरागिणः साधकस्य स्वयं पथसञ्चालनं कर्तुं यतते। पूज्याः महाराजाः कथयन्ति स्म, हो यस्य परमात्मनः ममास्ति कामना, यस्मिन् धरातले स्थितः अहं, तस्मिन् धरातले स्वयं सन्नद्धो भूत्वा यावत् आत्मा जागृतः न भवति तावत् सुचारुरूपेण साधनारम्भः न भवति। ततः साधकेन यत् किञ्चित् पार्यते तत् तस्यैव अनुदानमस्ति। साधकस्तु निमित्तमात्रं भूत्वा तस्य संकेतेन आदेशेन च चलति। साधकस्य सफलता तस्य अनुदानमस्ति। एतादृशस्य अनुरागिणः कृते
स्वदृष्ट्या पश्यति दर्शयति च स्वस्वरूपं यावत् प्रापयति च। एतदेव श्रीकृष्णः कथयति यत् मम द्वारा हतान् मारय शत्रून् इमान् निश्चयरूपेण जेष्यसि। अहं समुपस्थितः अस्मि। संजय उवाच। एतत् श्रुत्वा वचनं केशवस्य कृताञ्जलिर्वेपमानः किरीटी नमस्कृत्वा भूय एवाह कृष्णं सगद्गदं भीतभीतः प्रणम्य। संजयः अब्रवीत्, अर्थात् यत्किञ्चिद् अर्जुनः ददर्श तथैव संजयः दृष्टवान्। अज्ञानाच्छादितमनाः प्रज्ञाचक्षुः धृतराष्ट्रः अस्ति, किन्तु एतादृशं मनः अपि संयमस्य माध्यमेन पश्यति, शृणोति, बुध्यते च। अतः केशवस्य एतान् उपर्युक्तान् वचनसमूहान् श्रुत्वा किरीटधारी धनञ्जयः भयभीतो भूत्वा कम्पमानः करबद्धः प्रणम्य पुनः श्रीकृष्णं श्लथकण्ठः प्रोवाच। अर्जुन उवाच। स्थाने ऋषिकेश तव प्रकीर्त्या जगत्प्रहृष्यत्यनुरज्यते च रक्षांसि भीतानि दिशो द्रवन्ति सर्वे नमस्यन्ति च सिद्धसङ्घाः। अंतर्यामिन् हे ऋषिकेश, समुचितमेतत् यद्भवतः कीर्त्या संसारः हर्षितः अस्ति, तथा अनुरागञ्च लभते। भवतः महिम्नैव भयभीताः राक्षसाः दिक्षु विदिक्षु पलायन्ते, अपरे सिद्धगणसमुदायाः भवन् महिमानं दृष्ट्वा नमस्कुर्वन्ति। कस्माच्च तेन न मेरन्महात्मन् गरीयसे ब्रह्मणोऽप्यादिकर्त्रे अनन्तदेवेश जगन्निवास त्वमक्षरं सदसत्तत्परं यत्। हे महात्मन्, ब्रह्मणोऽपि प्रथमकर्तारं सर्वश्रेष्ठं भवन्तं ते कथं न प्रणमेयुः? कुतो हि हे अनंत, हे देवेश, हे जगन्निवास, सदसतोः परमक्षरमक्षयस्वरूपः भवानेवास्ति। अर्जुनः अक्षयस्वरूपस्य प्रत्यक्षं दर्शनमकरोत्। केवलं बौद्धिकस्तरेण कल्पनया मान्यतया वा न कापीदृशी स्थितिः प्राप्यते या भवेत् अक्षया। अर्जुनस्य प्रत्यक्षदर्शनं तस्य आन्तरिकानुभूतिः एव अस्ति। सविनयम् अब्रवीत्। त्वमादिदेवः पुरुषः पुराण त्वमस्य विश्वस्य परं निधानम् वेत्तासि वेद्यं च परं च धाम त्वया ततं विश्वमनन्तरूप। भवान् आदिदेवः सनातनपुरुषः अस्य जगतः भवान् परमाश्रयः ज्ञाता ज्ञेयश्चास्ति तथा
परमधाम अस्ति। हे अनंत स्वरूप, संपूर्णमिदं जगत् भवद्व्याप्तमस्ति। भवान् सर्वत्रैव। वायुर्यमोऽग्निर्वरुणः शशाङ्कः प्रजापतिस्त्वं प्रपितामहश्च। नमो नमस्तेऽस्तु सहस्रकृत्वः पुनश्च भूयोऽपि नमो नमस्ते। भवानेव वायुः, यमराजः, अग्निः, वरुणः, चन्द्रमास्तथा प्रजानां स्वामी ब्रह्मा तथा ब्रह्मणः पितास्ति। भवते भूयो भूयो नमोस्तु। पुनस्तु वारं वारं नमो नमः। अतिशय श्रद्धया भक्त्या च प्रणमतः अर्जुनस्य मनः न तृप्यति। सः वदति, नमः पुरस्तादथ पृष्ठतस्ते। नमोऽस्तु ते सर्वत एव सर्व। अनन्तवीर्यामितविक्रमस्त्वं सर्वं समाप्नोषि ततोऽसि सर्वः। हे बहु सामर्थ्यवान्, भवते पृष्ठतः पुरतश्च नमः। सर्वात्मन्, भवते सर्वतः नमः। कुतो हि हे अनंत पराक्रमशालिन्, भवान् सर्वतो जगत् व्याप्तं कृतवान् अस्ति। अतएव भवानेव सर्वरूपः सर्वत्रोऽस्ति। एवं प्रकारेण अर्जुनः वारं वारं नमस्कारं कृत्वा भयभीतः सन् स्वापराधस्य क्षमापनाय क्षमां याचते। सखेति मत्वा प्रसभं यदुक्तम्, हे कृष्ण हे यादव हे सखेति। अजानता महिमानं तवेदं, मया प्रमादात् प्रणयेन वापि। भवतः ईदृक् प्रभावम् अजानानः भवन्तं सखारूपेण मित्ररूपेण मत्वा मम द्वारा कदाचित् प्रेम्णा कदाचिच्च प्रमादात् हे यादव हे कृष्ण हे सखे इति प्रकारेण हठपूर्वकं कथितं। तथा यच्चावहासार्थमसत्कृतोऽसि विहारशय्यासनभोजनेषु एकोऽथवाप्यच्युत तत्समक्षम् तत्क्षामये त्वामहमप्रमेयम्। हे अच्युत, परिहासाय विहाराय शय्यायाम् आसने भोजनादौ च एकलः समूहे वा तेषां प्रतिपक्षिणां पुरतः अपि भवान् नैकदा अपमानितः। तस्य जातस्य अपराधस्य कृते भवतः क्षमां याचे। कथं क्षमां करोतु भवान्? पितासि लोकस्य चराचरस्य, त्वमस्य पूज्यश्च गुरुर्गरीयान्। न त्वत्समोऽस्त्यभ्यधिकः कुतोऽन्यो, लोकत्रयेऽप्य प्रतिमप्रभाव। भवान् अस्य चराचरस्य संसारस्य पिता। गुरुतः अपि गुरुः अतिपूजनीयश्चास्ति। यस्य नास्ति किमपि प्रतिमानमेवं
अप्रतिमप्रभाववान् भवत्तुल्यं त्रिषु लोकेषु नापरः कोऽपि पुनरधिकः कथं भविष्यति। भवान् सखापि नहि, सखा तु समकक्षः भवति। तस्मात् प्रणम्य प्रणिधाय कायम् प्रसादये त्वामहमीशमीड्यम्। पितेव पुत्रस्य सखेव सख्युः प्रियः प्रियायार्हसि देव सोढुम्। भवान् अखिलस्य जगतः पितास्ति, अतएव स्वशरीरं सम्यग् रूपेण भवतश्चरणेषु समर्प्य प्रणामं कृत्वा स्तुत्यं भवन्तं प्रसादयितुं प्रार्थये। हे देव, पिता यथा पुत्रस्य, सखा यथा सख्युः, पतिश्च यथा प्रियकान्तायाः अपराधं क्षमते, तथैव भवानपि मम अपराधान् क्षन्तुमर्हः। अपराधः किमासीत्? अहं कदापि हे यादव, हे सखे, हे कृष्ण इति सम्बोधनम् अकरवम्। उक्तसम्बोधनं समाजे तथैकान्तेऽपि मया व्यवहृतम्। भोजनसमये शयनकालेऽपि पूर्वोक्तं सम्बोधनं प्रयुक्तं मया। किं कृष्ण इति कथनम् आसीदपराधः? कृष्णवर्णस्तु तस्य आसीत्, न तु गौरः। यादवकथनमपि नासीदपराधः, कुतो हि यदुकुले जन्म जातम्। सखे इति कथनमपि नासीदपराधः, यतो हि स्वयं कृष्णः स्वम् अर्जुनस्य सखा मन्यते स्म। यदा कृष्णकथनम् अपराध एव अस्ति, वारमेकं कृष्णकथनस्य अपराधाय भूयो भूयो याचते क्षमाम्। तदा जपः कस्य नाम्नः भवेत्? किं नाम ग्राह्यम्? वस्तुतः चिन्तनस्य यद्विधानं स्वयं श्रीकृष्णः निर्दिष्टवान्, तथैव जनैः कर्तव्यम्। तेन पश्चादुक्तम् ओम् इत्येकाक्षरं ब्रह्म व्याहरन् माम् अनुस्मरन्, अर्थात् अर्जुन ओम् अलम् एतदेव अक्षयब्रह्मणः परिचायकमस्ति। अस्य त्वं जपं कुरु, मम च ध्यानं धारय। यतो हि तस्मिन् परमभावे प्रवेशे मिलिते सति तस्य महापुरुषस्य अपि एतदेव नामास्ति। यदुक्ताव्ययस्य परिचायकमस्ति। प्रभावदर्शनानन्तरम् अलगत् अर्जुनस्य यद् अयं न कृष्णः न च गौरः न सखा न यादवः अयन्तु अक्षय ब्रह्मस्थितिवान् अस्ति महात्मा। सम्पूर्णायां गीतायां श्रीकृष्णः 5 वारम् ओम् इत्यस्य उच्चारणाय प्रेरणां दत्तवान्। इदानीं चेत् जपस्य करणं भवेत्, तदा कृष्ण कृष्ण इति नोक्त्वा ओम् इत्यस्य जपः कर्तव्यः। प्रायः भावुकाः जनाः कमपि पन्थानम् अन्वेषयन्ति। केचन तु ओम् इति जपस्य अधिकारानधिकारविवेचने सन्ति भयभीताः। केचन तु महात्मनां साक्ष्यं समुपस्थापयन्ति, अथवा केचन तु श्रीकृष्ण एव नहि, कृष्णादपि पूर्वं राधा तथा गोपीनामपि नाम जपं कृष्णं प्रसादयितुं कुर्वन्ति। पुरुषः श्रद्धामयः अस्ति, अतस्तेषाम् उपर्युक्तविधानेन जपः भावुकतायाः प्रतीकः अस्ति। यदि भवन्तः सन्ति भावुकाः सत्यतः, तदा श्रीकृष्णस्य आदेशस्य पालनं कुर्वन्तु।
सः अव्यक्तरूपेण स्थितः सन्नपि भवतः दूरं विभाव्यते, किन्तु तस्य वचनानि तु भवतः समक्षं वर्तन्ते। तस्य आज्ञापालनम् अनिवार्यम्, अन्यथा ब्रुवन्तु गीतायां भवतः स्थानं किमस्ति? आम्, एतत्तु अवश्यमस्ति यत् अध्येष्यते च य इमं श्रद्धावान् अनुसूयश्च शृणुयादपि यो नरः, नाम यः अध्ययनं करोति शृणोति स ज्ञानं तथा यज्ञं ज्ञातुं प्रभवति, शुभान् लोकान् लभते, अतो हि कर्तव्यम् अध्ययनम्। प्राणापानयोः चिन्तने कृष्णनाम्नः क्रमः ध्यानार्थं ग्रहणे न समागच्छति। बहवः भावुकाः जनाः भावुकतया केवलं राधे राधे जपितुं लगन्ति। साम्प्रतं कस्मिन्नपि कार्ये जातेऽवरोधे प्रशासनिकाधिकारिणां क्षेत्रे तदा जनाः तम् अधिकारिणं स्वानुकूलम् अनुनेतुम् अधिकारिणां सम्बन्धिभिः, मित्रैः, सुहृद्भिः, भार्यादिभिश्च प्रभावं दृढयितुं परम्परा प्रचलिता विद्यते। जनाश्चिन्तयन्ति सम्भवतः परमात्मनः गेहेऽपि अधिकारिणामिव प्रक्रिया प्रचलन्ती भविष्यति। अतस्तैः कृष्ण कृष्ण इति नामकीर्तनं विहाय राधे राधे इति कथनमारब्धम्। ते कथयन्ति राधे राधे श्याममिलादे। राधा स्वयम् एकदा जाता वियुक्ता पुनर्नामिलत् कृष्णेन। सा राधा कथं भवन्तं मेलयिष्यति कृष्णेन? अतो हि अपरेषां सन्देशम् उपदेशं सङ्केतं च परित्यज्य केवलं श्रीकृष्णस्य उपदेशम् अक्षरशः पालयन्तु भवन्तः। ओम् इत्यस्य जपं कुर्वन्तु। आम्, एतावद् उचितमस्ति यत् राधा मम आदर्शः अस्ति। तेनैव मनोयोगेन परमानुरागेण अस्माभिः अपि भजनीयम्। यदि परमात्मा प्राप्तिः अस्ति अभीष्टा, तर्हि राधावत् विरहानुभवं कुरु। अग्रेपि धनञ्जयः कृष्ण इति सम्बोधनं कृतवान्। कृष्णः तस्यासीत् प्रचलितं नाम। इत्थम् अनेकानि नामानि कृष्णस्य आसन्, यथा गोपाल इत्यादयः। किन्तु नैके साधकाः गुरु गुरु तथा गुरोः प्रचलितं नाम भावुकतावशतो जपितुं वाञ्छन्ति। किन्तु परमात्मा प्राप्तेः अनन्तरं प्रत्येकं महापुरुषस्य नाम तदेव यस्मिन् शाश्वते सः स्थितः अस्ति। बहवः शिष्याः पृच्छन्ति, गुरुदेव, यदा भवतः ध्यानं कुर्मः तदा परमप्राचीनम् ओम् इत्यस्य नाम्नः जपं किमर्थं विधेयम्? गुरु गुरु अथवा कृष्ण कृष्ण इति कथं न भजेम? किन्तु अत्र योगेश्वरः सुस्पष्टं निर्णयं दत्तवान् यत् अव्यक्तस्वरूपे विलयेन सह महापुरुषस्य अपि तदेव नाम यस्मिन् स रमते। कृष्णसम्बोधनमासीत् न तु जपस्य नाम। योगेश्वरं श्रीकृष्णं प्रति अर्जुनः स्वापराधानां निवारणाय क्षमां याचितवान्। कृष्णं पूर्ववत् स्वाभाविकस्थितौ प्रवर्तमानाय अपि प्रार्थितवान्। श्रीकृष्णः मानितवान्, पूर्ववद् अभवत्, अर्थात् क्षमामपि कृतवान्। स न्यवेदयत्, अदृष्टपूर्वं हृषितोऽस्मि दृष्ट्वा भयेन च प्रव्यथितं मनो मे
तदेव मे दर्शय देवरूपम् प्रसीद देवेश जगन्निवास। इदानीं यावत् अर्जुनस्य समक्षं योगेश्वरः विश्वरूपे वर्तते, अतः सः कथयति, यन्मया पूर्वम् अनवलोकितं भवतः इदम् आश्चर्यमयं रूपं दृष्ट्वा परमप्रमुदितोऽस्मि, तथा सहैव मम मनः भयात् व्याकुलमपि भवन्नस्ति। पूर्वं तु सखारूपेण जानामि स्म, धनुर्विद्यायां कदाचित् आत्मानं प्रखरं तीव्रं च प्राप्नोमि स्म, किन्तु साम्प्रतं प्रभावं दृष्ट्वा भयं समुत्पद्यते। अतीते अध्याये प्रभावं श्रुत्वा स आत्मानं ज्ञानिनं मन्यते स्म। ज्ञानी न कुत्रापि बिभेति। वस्तुतः प्रत्यक्षदर्शनस्य प्रभावः विलक्षणः भवति। सर्वं तथ्यं श्रवणे स्वीकरणे च पश्चात् सर्वं ज्ञातुं शेष एव मिलति। स कथयति, पूर्वम् अनवलोकितम् इदं भवतः रूपं दृष्ट्वा प्रसीदामि अहम्, मनो मे भयात् व्याकुलायते। अतः हे देव प्रसीदतु भवान्। हे देवेश, हे जगन्निवास, भवान् मां पूर्वरूपं दर्शयतु। कीदृशं रूपं द्रष्टुमिच्छति स्म? किरीटिनं गदिनं चक्रहस्तम् इच्छामि त्वां द्रष्टुमहं तथैव। तेनैव रूपेण चतुर्भुजेन सहस्रबाहो भव विश्वमूर्ते। अहं भवन्तं पूर्ववत् शिरसि मुकुटधारिणं करे गदां चक्रं च धारयन्तं द्रष्टुमिच्छामि। अतएव हे विश्वरूप, हे सहस्रबाहो, भवान् स्वचतुर्भुजरूपं दधातु। कीदृशं रूपं द्रष्टुमियेष? चतुर्भुजं रूपम्। इदानीं द्रष्टव्यमस्ति यत् चतुर्भुजं रूपं किमस्ति। श्रीभगवानुवाच, मया प्रसन्नेन तवार्जुनेदं रूपं परं दर्शितमात्मयोगात्। तेजोमयं विश्वमनन्तमाद्यं यन्मे त्वदन्येन न दृष्टपूर्वम्। अनेन प्रकारेण अर्जुनस्य प्रार्थनां श्रुत्वा ब्रवीति श्रीकृष्णः, अर्जुन, मया कृपापूर्वकं स्वयोगशक्तिप्रभावतः परमतेजोमयं सर्वस्य आदिमं सीमारहितं स्वविश्वरूपं त्वाम् अदर्शयम्, यद्रूपं त्वदतिरिक्तम् इतः पूर्वं न केनापि दृष्टम्। न वेदयज्ञाध्ययनैर्न दानैः न च क्रियाभिर्न तपोभिरुग्रैः एवं रूपः शक्य अहं त्रिलोके द्रष्टुं त्वदन्येन कुरु प्रवीर। अर्जुन, अस्मिन् मनुष्यलोके एवं प्रकारः विश्वरूपधारकः अहं न वेदैः न यज्ञैः नाध्ययनैः न दानैः न क्रियाभिः न उग्रतपोभिः किं बहुना त्वदतिरिक्तेन न अन्येन केनचित् द्रष्टुं सम्भाव्यते। अर्थात् त्वदतिरिक्तं रूपमिदं नान्यः कश्चित् द्रष्टुं शक्नोति।
तदा तु गीतेयं भवतः कृते निष्प्रयोजना। भगवद्दर्शनस्य अपि योग्यता अर्जुनं यावत् सीमिता अभवत्। यदा हि पूर्वं समुपदिष्टं श्रीकृष्णेन यद् अर्जुन रागभयक्रोधादिभिः रहिताः अनन्यमनोभिः मम शरणं समायाताः बहवः जनाः ज्ञानरूपतपसा पूताः भूत्वा साक्षात् मम स्वरूपं प्राप्तवन्तः। अत्र कथयति कृष्णः, त्वां विहाय नान्यः कश्चित् द्रष्टुं शशाक न च भविष्येऽपि कोऽपि द्रक्ष्यति। अतः अर्जुनः कोऽस्ति? किं कश्चित् पिण्डधारकः अस्ति? कश्चित् शरीरधारकः अस्ति? नहि, वस्तुतः अनुरागः एव अस्ति अर्जुनः। अनुरागहीनः पुरुषः न कदापि द्रष्टुं शशाक, न भविष्येऽपि कदापि द्रक्ष्यति। सर्वतश्चित्तं समाकृष्य एकमात्रेष्टस्यानुरागः एव अनुरागः समुच्यते। अनुरागिणः कृते एव प्राप्तेः विधानमस्ति। मा ते व्यथा मा च विमूढभावो दृष्ट्वा रूपं घोरमीद्रिं ममेदम् व्यपेतभिः प्रीतमनाः पुनस्त्वं तदेव मे रूपमिदं प्रपश्य। अनेन प्रकारेण मम विकरालं रूपं दृष्ट्वा त्वं व्याकुलो मा भूः, तथा मूढभावमपि मा गमः। यत् व्यग्रीभूय स्वेष्टात् पृथक् अपि न भवेः। साम्प्रतं त्वं भयरहितः प्रीतियुक्तमनसा पूर्वतनं मे चतुर्भुज रूपं पश्य पुनः। सञ्जय उवाच। इत्यर्जुनं वासुदेवस्तथोक्त्वा स्वकं रूपं दर्शयामास भूयः। आश्वासयामास च भीतमेनं भूत्वा पुनः सौम्य वपुर्महात्मा। सञ्जयः निजगाद सर्वत्र वासकर्ता देवः वासुदेवः अनेन प्रकारेण अर्जुनं सम्बोध्य पुनः पूर्ववत् स्वरूपं दर्शयामास। पुनः महात्मा कृष्णः सौम्यं वपुः अर्थात् प्रसन्नो भूत्वा भयभीतम् अर्जुनम् आश्वस्तवान्। अर्जुनः अब्रवीत्। अर्जुन उवाच। दृष्ट्वेदं मानुषं रूपं तव सौम्यं जनार्दन इदानीमस्मि संवृत्तः सचेताः प्रकृतिं गतः। जनार्दन, भवतः शान्तं मानवरूपम् अवलोक्य साम्प्रतम् अतीव प्रसन्नचित्तोऽस्मि, स्वस्वभावं प्राप्तोऽस्मि। अर्जुनेन इतः पूर्वं प्रार्थितः श्रीकृष्णः यत् भगवन् मां पौर्वं चतुर्भुजरूपं दर्शय। योगेश्वरः दर्शितवान् अपि, किन्तु यदा अर्जुनः पूर्वम् अवलोकितवान् तदा तस्य किं फलम्? मानुषं रूपम्, मनुष्यस्य रूपम् अपश्यत्। वस्तुतः प्राप्तेः अनन्तरं महापुरुषः एव चतुर्भुजः तथा अनन्तभुजः कथ्यते।
द्विभुजः पुरुषस्तु समुपविष्टः विद्यते समक्षम् अनुरागिणः, किन्तु कश्चिदन्यत्रतश्चेत् स्मरणं करोति तदा स एव महापुरुषः तेन स्मरणकर्त्रा जागृतः रथी भूत्वा तस्यापि मार्गदर्शनं करोति। भुजः कार्यस्य प्रतीकः अस्ति। स एव आभ्यन्तरेऽपि कार्यं कुरुते, बहिरपि एष एव चतुर्भुजस्वरूपः। तस्य हस्तेषु शङ्खः, चक्रं, गदा, पद्मे च क्रमशः वास्तविक लक्ष्यघोषः, साधनचक्रस्य प्रवर्तनम्, इन्द्रियाणां दमनं, निर्मलनिर्लेपकार्यक्षमतायाः मात्र प्रतीकाः सन्ति। एतदेव कारणमस्ति यच्चतुर्भुजरूपेण कृष्णम् अवलोकिते सत्यपि अर्जुनः तं मानवरूपेणैव लेभे। चतुर्भुजः महापुरुषाणां स्वरूपेण शरीरेण च कार्यसम्पादनस्य विधिविशेषस्य अभिधानम् अस्ति, न तु चतुर्णां पाणिनाम् आसीत् कश्चित् कृष्णः। श्रीभगवानुवाच। सुदुर्दर्शमिदं रूपम् दृष्टवानसि यन्मम, देवाप्यस्य रूपस्य नित्यं दर्शनकाङ्क्षिणः। महात्मा श्रीकृष्णः प्रावोचत्, अर्जुन, ममेदं रूपं दर्शनाय अतिपरमदुर्लभमस्ति। यादृशं रूपं त्वं दृष्टवान्, यतो हि देवाः अपि सदैव इदं रूपं दिदृक्षन्ते। यथार्थतः सर्वे जनाः साधुपुरुषं सत्पुरुषं वा परिचेतुं न शक्नुवन्ति। पूज्य सत्सङ्गिनः महाराजाः अन्तःप्रेरणावन्तः महापुरुषाः आसन्, किन्तु जनाः तं प्रमत्तं जानन्तः आसन्। कांस्कान् पुण्यात्मनः प्रत्यभवत् आकाशवाणी, यदिमे सद्गुरवः। केवलम् असौ सद्गुरुः तं हृदयेन जग्राह, तस्य स्वरूपञ्च साक्षात्कृतवान्, स्वगतिञ्च साधयामास। अयमेव कृष्णः कथयति यत् यस्य हृदये दैवी सम्पज्जागृता भवति, ते देवाः अपि सदा इदं रूपं द्रष्टुं कामयन्ते। तर्हि किं भवान् यज्ञेन, दानेन, वेदाध्ययनेन वा द्रष्टुं शक्नोति? कृष्णः कथयति, नाहं वेदैर्न तपसा न दानेन न चेज्जया शक्य एवं विधो द्रष्टुम् दृष्टवानसि मां यथा। नाहं वेदैः न तपोभिः न दानैः न च यज्ञैः इत्थं रूपेण द्रष्टुं सुलभोऽस्मि यथा त्वं दृष्टवान्। तदा किं भवन्तं द्रष्टुं नापरः कश्चित् अन्यः उपायः वर्तते? कथयति कृष्णः, अस्ति एकः उपायः। भक्त्या त्वनन्यया शक्य अहमेवं विधोऽर्जुन ज्ञातुं द्रष्टुं च तत्त्वेन प्रवेष्टुं च परन्तप। श्रेष्ठ तपस्विन अर्जुन, अनन्य भक्तिद्वारेण अर्थात् मदतिरिक्तं नान्यस्य कस्यापि देवस्य
ध्यानं स्मरणं कुर्वन् अनन्यश्रद्धया तु अहम् इत्थं प्रत्यक्षं द्रष्टुं तत्त्वतः साक्षात् ज्ञातुं तथा तत्त्वे प्रवेष्टुं सुलभोऽस्मि। अर्थात् तस्य परमतत्त्वस्य प्राप्तेः एकमात्रं सुगमसाधनम् अनन्यभक्तिः एव अस्ति। अन्ते चलित्वा ज्ञानमपि अनन्यभक्तौ परिणतं भवति। यथातीते सप्तमाध्याये द्रष्टव्यमस्ति। साम्प्रतमितः पूर्वं श्रीकृष्णेनोक्तम्, अर्जुन, त्वां विहाय ममेदं रूपं न केनापि दृष्टं न च कोऽपि द्रक्ष्यति। अत्र अघोषयत् अनन्यभक्त्या मां न केवलं द्रष्टुं शक्यते, अपि तु साक्षात् रूपेण ज्ञातुं मयि सम्प्रवेष्टुं शक्यते। अर्थात् अर्जुनः इति अनन्यभक्तस्य संज्ञास्ति। इयम् एकस्याः अवस्थायाः नाम अस्ति। अनुरागः एव अर्जुनः। अन्ते पुनः योगेश्वरः वदति, मत्कर्म कृन्मत्परमो मद्भक्तः संगवर्जितः निर्वैरः सर्वभूतेषु यः स मामेति पाण्डव। अर्जुन, यः पुरुषः मम निर्देशानुसारेण कर्माणि अर्थात् नियतकर्म यज्ञार्थं कर्म करोति, मत्परमः नाम मम परायणो भूत्वा करोति, यो मे अनन्यभक्तोऽस्ति, संगवर्जितः नाम किन्तु संगदोषे वर्तमानः सः कर्म न भवितुं शक्नोति। अतः संगदोषरहितः समस्तप्राणिवर्गे वैरभावविमुक्तः यो भवति स मां प्राप्नोति। तर्हि किम् अर्जुनः युद्धम् अकरोत्? प्रणं कृत्वा असौ अर्जुनः किं स्ववैरिणः जयद्रथादीन् हतवान्? यदि तान् हन्ति तर्हि भगवन्तं द्रष्टुं न सक्षमः। यदा तु अर्जुनः दृष्टवान् अस्ति, एतेन सिद्ध्यति यत् गीतायाम् एकः अपि श्लोकः नैतादृशः वर्तते यो बहिः घातप्रतिघातयोः समर्थनं कुर्वन् मिलेत्। यो निर्दिष्टकर्मणः यज्ञस्य प्रक्रियायाः आचरणं करिष्यति, यः अनन्यभावेन तं परित्यज्य अपरस्य स्मरणमपि न करिष्यति, यः संगदोषरहितः भविष्यति, तर्हि युद्धं कीदृशम्? यदि भवतः संसर्गे सान्निध्ये वा कश्चिदस्ति एव न हि, तदा भवान् केन सह युद्धं करिष्यति? सर्वेषु प्राणिषु यः वैरभावरहितः मनसापि कमपि सन्तापयितुं कल्पनामपि न कुर्वीत, स मां प्राप्तं कर्तुं शक्नोति। तर्हि किम् अर्जुनः युद्धम् अवाञ्छयत्? कदापि नहि। यद्यपि संगदोषात् पृथक् भूत्वा यदा भवान् अनन्यचिन्तने नियुक्तो भवति, निर्धारितयज्ञस्य क्रियायां प्रवृत्तिः जागर्ति, तस्मिन् समये परिपन्थिनः रागद्वेषकामक्रोधादयः दुर्जयाः शत्रवः बाधारूपेण प्रत्यक्षायन्ते। तेभ्यः पारप्राप्तिः एव युद्धम् अस्ति। निष्कर्षः। अस्य अध्यायस्य आरम्भे कथितम् अर्जुनेन, भगवन्, भवतां विभूतीनां सविस्तरं श्रवणं मया कृतं, येन
मम अयं मोहः अभवन्नष्टः। अज्ञानस्य शमनं जातं, किन्तु यथा भवता घोषितं यदहं सर्वत्रास्मि तदहं प्रत्यक्षं द्रष्टुं कामये। यदि मया दर्शनं कर्तुं शक्येत तदा तदेव स्वरूपं दर्शयतु। अर्जुनः प्रियः सखासीत्, अनन्यसेवकश्चासीत्। अतएव योगेश्वरः श्रीकृष्णः अर्जुनस्य प्रस्तावस्य प्रतिवादं न कृत्वा त्वरितं विश्वरूपं दर्शयितुं प्रारेभे। यदिदानीं ममान्तराले सप्तर्षयः, तेभ्यः अपि पूर्वं भवः ब्रह्माणं विष्णुञ्च पश्य। सर्वत्र प्रसृतं मम तेजः पश्य। ममैव शरीरे एकस्थानस्थितस्त्वं चराचरं जगत् अवलोकय। किन्तु धनञ्जयः नेत्रे मृजन्नेव स्थितः अभवत्। एवं प्रकारेण योगेश्वरः कृष्णः 2-3 श्लोकं यावत् अनवरतं प्रदर्शनम् अकरोत्। किन्तु अर्जुनः न किञ्चित् विलोकयामास। सर्वाः विभूतयः योगेश्वरे कृष्णे तदानीमपि आसन्, किन्तु अर्जुनाय स कृष्णः सामान्यपुरुषवत् दृष्टिपथायितः। तदैवं दर्शयन् योगेश्वरः श्रीकृष्णः सहसा विरराम। कथयति च, अर्जुन, आभ्याम् अक्षिभ्यां त्वं मां द्रष्टुं न शक्नोषि। स्वबुद्ध्या त्वं मां परिचेतुं न शक्ष्यसि। साम्प्रतं तुभ्यमहं तद्दृष्टिं ददामि यया त्वं मां द्रष्टुं शक्ष्यसि। भगवान् तु समक्षं स्थितः आसीत्। अर्जुनः अवलोकितवान्, वस्तुतः दृष्टवान्। दर्शनानन्तरं क्षुद्रत्रुटीनां कृते क्षमायाचनां कर्तुम् अलगत्, या वस्तुतः नासन् त्रुटयः। उदाहरणार्थं, भगवन् कदाचिदहं भवन्तं कृष्ण, यादव, कदाचिच्च सखा इति उक्त्वा सम्बोधनम् अकरवम्। एतदर्थं भवान् मां क्षम्यताम्। श्रीकृष्णः अकरोत् क्षमामपि, यतोहि पार्थस्य प्रार्थनाम् आकर्ण्य स्वं स्वरूपं सन्धार्य धैर्यं ददौ। वस्तुतः कृष्ण इति सम्बोधनं नासीदपराधः। असौ श्यामवर्णः आसीद् एव, गौरः कथं सम्बोधयेत्? यदुवंशे तु अभवज्जन्म, तर्हि यादवकथने कोऽपराधः? श्रीकृष्णः तु आत्मानम् अर्जुनस्य सखायं मन्यते स्म। वस्तुतस्तु प्रत्येकं साधकः महापुरुषं प्रथममेव जानाति। केचन तं रूपाकारेण च सम्बोधयन्ति, केचन तस्य वृत्त्याधारेण सम्बोधयन्ति, केचन तु तं स्वसमकक्षं मन्यन्ते। तस्य यथार्थस्वरूपं न अवगच्छन्ति। तस्य अचिन्त्यस्वरूपम् अर्जुनः ज्ञातवान्। तदा तु जातः बोधः, नायं कृष्णः नायं गौरः, न कस्मिन् कुले जातः, न कस्यापि सखैवास्ति। एतत्तुल्यः न कोऽपि। तर्हि कीदृशः सखा, कीदृशस्तुल्यः? अयं तु अचिन्त्यस्वरूपः। यदर्थम् अयं स्वयं ज्ञापयेत्, स एव एनं द्रष्टुं पारयति। अतः अर्जुनः स्वप्रारम्भिकभ्रान्तीनां कृते क्षमायाचनां कृतवान्। जागर्ति प्रश्नः, यदा कृष्ण इति कथनम् अपराधः अस्ति, तर्हि तस्य नामजपः कथं भवेत्? तदा तु योगेश्वरः कृष्णः जपाय स्वयं प्रैरयत्। जपस्य यं विधिम् उक्तवान्, तेन विधिना भवानपि चिन्तनं स्मरणं च विदधीत। स विधिः अस्ति
ओम इत्येकाक्षरं ब्रह्म व्याहरन् मामनुस्मरन् नाम ओम इति अक्षय ब्रह्मणः पर्यायः अस्ति। ओ अहं स ओम यः व्याप्तोऽस्ति, सा सत्ता मयि तिरोहिता अस्ति। अयमेवास्ति ओम इत्यस्य आशयः। भवान् अस्य जपं करोतु, ध्यानञ्च मम धारयतु। कृष्णः रूपं स्वकीयं नाम च ओम इति उपदिदेश। अर्जुनेन प्रार्थना कृता यत् चतुर्भुज रूपं मां दर्शय। कृष्णः तमेव सौम्यं रूपं दधार। अर्जुनः कथितवान्, भगवन्, भवतः इमं सौम्यं मानवं स्वरूपम् अवलोक्य अहं प्रकृतिस्थः अभवम्। याचितवान् चतुर्भुज रूपं, दर्शितवान् मानुषं रूपम्। वस्तुतः शाश्वते प्रवेशकर्ता योगी शरीरेण इहोपविष्टोऽस्ति। बहिरुभाभ्यां कराभ्यां करोति कार्यं सहैव च अंतरात्मना। जागृतो भूत्वा यतोपि यः भाविकं स्मरणं करोति, युगपत् सर्वत्र तस्य हृदयेन जागृतो भूत्वा प्रेरकरूपेण कार्यं करोति। हस्तः तस्य कार्यस्य प्रतीकः अस्ति। अयमेव चतुर्भुजः। श्रीकृष्णः प्रावोचत्, अर्जुन, त्वदतिरिक्तं मम रूपं द्रष्टुं न कः अपि अपारयत्, न च भविष्ये कश्चित् द्रष्टुं शक्ष्यति। तदा तु गीता मदर्थं निष्प्रयोजना। किन्तु नहि, योगेश्वरः कथयति, अस्ति एकः उपायः। यः मम अनन्यभक्तः ममातिरिक्तम् अपरस्य कस्यापि स्मरणं न कृत्वा ममैव चिन्तकः अस्ति, तस्य अनन्यभक्तिद्वारा अहं प्रत्यक्षं दर्शनाय, नाम यथा त्वं दृष्टवानसि तथा तत्त्वतः ज्ञानाय प्रवेशकरणाय चापि सुलभः अहम्। अर्थात् आसीत् अर्जुनः अनन्यभक्तः। भक्तेः परिमार्जितं रूपमस्ति अनुरागः। इष्टानुरूपं सुरतं मिलहि न रघुपति बिनु अनुरागा। अनुरागविहीनः पुरुषः स्वेष्टं कदापि न प्राप्तवान् न च लप्स्यते। नास्ति अनुरागः चेत् तर्हि कश्चित् लक्ष्यमितं योगं विदधीत। जपेत् तपेत् दद्याच्च सः न मिलति। अतः इष्टानुरूपं रागः अथवा अनन्यभक्तिश्च नितान्तमनिवार्या। अन्ते श्रीकृष्णः प्रोवाच, अर्जुन, मद्द्वारा निर्दिष्टं कर्म विधेहि। मम अनन्यभक्तो भूत्वा मम शरणागतः सन्, किन्तु संगदोषात् पृथक् भूय। संगदोषे कर्मेदं भवितुमेव न शक्नोति। अतः संगदोषः कर्मणि अस्मिन् बाधकः अस्ति। यो वैरभावविहीनः स एव माम् आसादयति। यदा नास्ति संगदोषः, मां विहाय नास्ति कश्चित् इष्टः, वैरस्य मानसिकसंकल्पः अपि न वर्तते, तदा युद्धं कीदृशम्? बहिर्जगति वादविवादाः भवन्तः दृश्यन्ते, किन्तु विजयः जेतृभ्यः अपि न मिलति। दुर्जयं संसाररूपी शत्रुम् असंगतारूपी शस्त्रेण छित्त्वा परमे प्रवेशप्राप्तिः एव वास्तविकः विजयः अस्ति, यदनु पराजयः नास्ति। अस्मिन् अध्याये कृष्णः अर्जुनाय दिव्यदृष्टिं ददौ, पुनः विश्वरूपम् अदर्शयत्। अतः ॐ तत्सदिति श्रीमद्भगवद्गीतासूपनिषत्सु
ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे विश्वरूपदर्शनयोगः नाम 11. इति श्रीमत्परमहंसपरमानन्दस्य शिष्यस्वामी अडगडानन्दकृते श्रीमद्भगवद्गीतायाः यथार्थगीताभाष्ये विश्वरूपदर्शनयोगः नाम 11. हरिः ओम् तत्सत्।